अथ 75तमः सर्गः। दिवम् तु तस्याम् यातायाम् शबर्याम् स्वेन तेजसा लक्ष्मणेन सह भ्रात्रा चिन्तयामास राघवः। चिन्तयित्वा तु धर्मात्मा प्रभावन्तम् महात्मना हितकारिणमेकाग्रम् लक्ष्मणम् राघवोऽब्रवीत्। दृष्टो मया श्रमः सौम्य बह्वाश्चर्यः कृतात्मना विश्वस्तमृगशार्दूलो नानाविहगसेवितः सप्तानाम् च समुद्राणाम् तेषाम् तीर्थेषु लक्ष्मणा उपस्पृष्टम् च विधिवत् पितरश्चापि तर्पिताः प्रणष्टमशुभम् यन्नः कल्याणम् समुपस्थितम् तेन त्वेतत्प्रहृष्टम् मे मनो लक्ष्मण सम्प्रति हृदये मेन रव्याघ्रशुभमाविर्भविष्यति तदा गच्छ गमिष्यावः पम्पान्ताम् प्रियदर्शना ऋष्यमूको गिरिर्यत्र नातिदूरे प्रकाशते यस्मिन् वसति धर्मात्मा सुग्रीवोऽंशुमतः सुतः नित्यम् वालिभयात्रस्तश्चतुर्भिः सह वानरैः अहम् त्वरे च तम् द्रष्टुम् सुग्रीवम् वानरर्षभम् तदधीनम् हि मे कार्यम् सीतायाः परिमार्गणम् इति ब्रुवाणम् तम् वीरम् सौमित्रिरिदमब्रवीत् गच्छावस्त्वरितम् तत्र ममापि त्वरते मनः आश्रमात्तु ततस्तस्मान्निष्क्रम्य सविशाम् पतिः आजगाम ततः पम्पाम् लक्ष्मणेन सह प्रभुः समीक्षमाणः पुष्पाढ्यम् सर्वतो विपुलद्रुमम् कोयष्टिभिश्चार्जुनकैः शतपत्रैश्च कीरकैः एतैश्चान्यैश्च बहुभिर्नादितम् तद्वनम् महत् स रामो विविधान् वृक्षान् सरांसि विविधानि च पश्यन् कामाभिसन्तप्तो जगाम परमम् ह्रदम् सतामासाद्य वै रामो दूरात् पानीयवाहिनीम् मतङ्गसरसम् नाम ह्रदम् समवगाहत तत्र जग्मतुरव्यग्रौ राघवौ हि समाहितौ स तु शोकसमाविष्टो रामो दशरथात्मजः विवेशनलिनीम् रम्याम् पङ्कजैश्च समावृता तिलकाशोकपुन्नागबकुलोद्दालकाशिनीम् रम्योपवनसम्बाधाम् पद्मसम्पीडितोदकाम् स्फटिकोपमतोयाम् ताम् श्लक्ष्णवालुकसन्तताम् मत्स्यकच्छपसम्बाधाम् तीरस्थद्रुमशोभिताम् सखीभिरिव संयुक्ताम् लताभिरनुवेष्टिताम् किन्नरोरगगन्धर्वयक्षराक्षससेविताम् नानाद्रुमलताकीर्णाम् शीतवारिनिधिम् शुभाम् पद्मसौगन्धिकैस्ताम्राम् शुक्लाम् कुमुदमण्डलैः नीलाम् कुवलयोद्घाटैर्बहुवर्णाम् कुथामिव अरविन्दोत्पलवतीम् पद्मसौगन्धिकायुताम् पुष्पिताम् रवणोपेताम् बर्हिणोद्घुष्टनादिताम् सताम् दृष्ट्वा ततः पम्पाम् रामः सौमित्रिणा सह विललाप च तेजस्वी रामो दशरथात्मजः तिलकैर्बीजपूरैश्च वटैः शुक्लद्रुमैस्तथा पुष्पितैः करवीरैश्च पुन्नागैश्च सुपुष्पितैः मालतीकुन्दगुल्मैश्च भण्डीरैर्निचुलैस्तथा अशोकैः सप्तपर्णैश्च केतकैरतिमुक्तकैः अन्यैश्च विविधैर्वृक्षैः प्रमदामिव शोभिताम् अस्यास्तीरे तु पूर्वोक्तः पर्वतो धातुमण्डितः ऋष्यमूक इति ख्यातश्चित्रपुष्पितपादपः हरिरक्षरजो नाम्नः पुत्रस्तस्य महात्मनः अध्यास्ते तु महावीर्यः सुग्रीव इति विश्रुतः सुग्रीवमभिगच्छत्वम् वानरेन्द्रम् नरर्षभ इत्युवाच पुनर्वाक्यम् लक्ष्मणम् सत्यविक्रमः कथम् मया विना सीताम् शक्यम् लक्ष्मण जीवितुम् इत्येवमुक्त्वा मदनाभिपीडितः स लक्ष्मणम् वाक्यमनन्यचेतनः विवेश पम्पाम् नलिनीमनोरमाम् तमुत्तमम् शोकमुदीरयाणः क्रमेण गत्वा प्रविलोकयन् वनम् ददर्श पम्पाम् शुभदर्शकाननाम्
अनेकनानाविधपक्षिसङ्कुलाम् विवेश रामः सह लक्ष्मणेन। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 75तमः सर्गः। अरण्यकाण्डम् सम्पूर्णम्।